अभिवादे अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। मन की बात इत्यस्य 88-अधिकैकशततमे अंके प्रधानमंत्री नरेंद्र मोदी देशस्य नूतनोपलब्धीनाम् अथ भविष्यप्रकल्पानां विषये कृतवान् उल्लेखम्। तमिलभाषादिविषयैः सह श्रीमद्भगवद्गीतायाः माहात्म्यसम्प्रसारक्रमे अपि प्रधानमन्त्रिणा स्वविचाराः प्रस्तुताः। अद्य प्रभृति समारब्धं भवेत् संसदः शीतकालिकं सत्रम्। उभयोः सदनयोः विशिष्टानि विधेयकानि भवेयुः प्रस्तुतानि। डिसेम्बर मासस्य 19 दिनाङ्कं यावत् आयोक्ष्यमाणे सत्रे भविष्यन्ति आहत्य 15 उपवेशनानि। निर्वाचनायोगेन 12 राज्येषु SIR इति गहन पुनरीक्षणक्रमस्य समयसीमा वर्धिता। डिसेम्बर मासस्य 11 दिनाङ्कं यावत् प्रचलिष्यति प्रक्रिया। विशेषसूचिपर्यवेक्षकेन दक्षिणवर्ती 24 परगना इत्याख्ये जनपदे गहन पुनरीक्षणक्रमस्य प्रक्रिया समीक्षिता। गोवाराज्ये पोर्चुगल पारगमनपत्रकं ये चितवन्तः ते भारतीयनागरिकत्वेन न अङ्गीकरिष्यन्ते इति। दिल्ल्यां राष्ट्रियराजधानीक्षेत्रे च प्रदूषणमालक्ष्य शीर्षन्यायालये वादश्रवणम् अद्य। वक्फ संशोधनविधिना सहैव श्रीकृष्णजन्मभूमिप्रकरणे अपि भवेत् वादश्रवणम्। भारत दक्षिणाफ्रीकादेशयोः मिथः क्रिकेट् क्रीडायाः स्पर्धात्रयान्विता एकदिवसीया शृङ्खला ह्यः प्रभृति समारब्धा जाता। ह्यः राञ्चीनगरे आयोजितायां प्रथमस्पर्धायां भारतेन दक्षिणाफ्रीकादलं 17 धावनाङ्कैः पराजितम्। सम्प्रति वार्ताः विस्तृतीकृताः। अद्य प्रभृति संसदः शीतकालिकस्य सत्रस्य समारम्भः जायते। संसदः शीतकालिकं सत्रम् एतस्य मासस्य 29 दिनाङ्कं यावत् प्रचलिष्यति। ह्यः सम्पन्नात् सर्वदलीयोपवेशनात् परं संसदीयकार्यमन्त्रिणा किरेन रिजिजू इत्येतेन सत्रमेतत् कार्यान्वयनदृष्ट्या समुचितं सिद्धं स्यात् इति भावितम्। प्रधानमंत्री नरेंद्र मोदी ह्यः मासिकस्य मन की बात इत्याख्यस्य प्रसिद्धस्य कार्यक्रमस्य 88-अधिकैकशततमम् अङ्कपरं नवीनं संस्करणं प्रस्तुतवान्। एतस्य साक्षात् प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च प्रसारवाहिन्या अन्याभिः वाहिनीभिः च जातम्। प्रधानमन्त्रिणा अत्र विविधविषयान् आधृत्य स्वमनोगतं प्रकाशितं। तदनुसारेण नवम्बर मासः विविधघटनासम्भृतः सिद्धः। तेन अत्र युवशक्तिं विकसितभारताधारत्वेन प्रतिपाद्य भारतशक्तेः प्रसङ्गाः अत्र चर्चिताः। तेन क्रीडा तमिलभाषादिविषयैः सह श्रीमद्भगवद्गीतायाः माहात्म्यसम्प्रसारक्रमे अपि स्वविचाराः प्रस्तुताः। मेरे प्यारे देशवासियों, हरियाणा के कुरुक्षेत्र में महाभारत का युद्ध हुआ था, ये हम सभी जानते हैं। लेकिन युद्ध के इस अनुभव को अब आप वहां महाभारत अनुभव केंद्र में भी साक्षात महसूस कर सकते हैं। इस अनुभव केंद्र में महाभारत की गाथा को 3D लाइट एंड साउंड शो और डिजिटल टेक्निक से दिखाया जा रहा है। 25 नवंबर को जब मैं कुरुक्षेत्र गया था तो इस अनुभव केंद्र के अनुभव ने मुझे आनंद से भर दिया था। साथियों, कुरुक्षेत्र में ब्रह्म सरोवर पर आयोजित अंतर्राष्ट्रीय गीता महोत्सव में शामिल होना भी मेरे लिए बहुत विशेष रहा। मैं ये देखकर बहुत प्रभावित हुआ कि कैसे दुनिया भर के लोग दिव्य ग्रंथ गीता से प्रेरित हो रहे हैं। इस महोत्सव में यूरोप और सेंट्रल एशिया सहित विश्व के कई देशों के लोगों की भागीदारी रही। इस महीने की शुरुआत में सऊदी अरब में पहली बार किसी सार्वजनिक मंच पर गीता की प्रस्तुति की गई है। यूरोप के लातविया में भी एक यादगार गीता महोत्सव आयोजित किया गया। इस महोत्सव में लातविया, एस्टोनिया, लिथुआनिया,
और अल्जीरिया के कलाकारों ने बढ़ चढ़ करके हिस्सा ली। अद्यतन्याः गीताजयन्त्याः अवसरम् अभिलक्ष्य युवशक्तेः समाह्वानं विधाय संस्कृतभारत्याः अखिलभारतीयगीताशिक्षणकेन्द्रप्रमुखः शिरीष भेडसगांवकरः तावत् स्ववक्तव्यं प्रकाशितवान्। अद्य श्रीमद्भगवद्गीता जयंती निमित्तम् अहं सर्वेभ्यः विशेषतः युवकेभ्यः शुभाशयान् ददामि। भगवद्गीता श्रीकृष्णस्य अर्जुनाय उपदेशः। अर्जुनः गीतायाः उपदेशं श्रुत्वा युद्धं कृतवान्। युद्धं तु युवकाः एव कर्तुं प्रभवन्ति। श्रीकृष्णस्य हेतुः धर्मसंस्थापना इति अनेन युद्धेन सफलः जातः। अधुना अस्माकं युवकाः अपि तदर्थम् एव संस्कृतं पठेयुः, भगवद्गीतां पठेयुः, भगवद्गीतायाः ज्ञानेन स्वजीवनस्यापि साफल्यं कुर्युः, अस्माकं राष्ट्रस्य अपि उत्थानं कुर्युः। तदर्थं सर्वेभ्यः शुभाशयः। वस्तुतः श्रीमद्भगवद्गीता आबालवृद्धजनान् सर्वदा सर्वथा च प्रेरयति। संस्कृतज्ञानेन सह श्रीमद्भगवद्गीतायाः संज्ञानं सर्वेभ्यः स्यात्। एतदर्थं ये बालाः ते अपि सर्वथा प्रेरकाः सिद्ध्यन्ति। तेषु एव बालेषु प्रतिभासम्पन्नः वृषवर्धनशर्मा इत्याख्यः संस्कृतपटुः बालः श्रीमद्भगवद्गीतायाः श्लोकविशेषं सव्याख्यानं प्रस्तुतवान्। सर्वेभ्यः गीताजयन्त्याः शुभाशयाः। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। एतस्य अन्वयः स्वनुष्ठितात् परधर्मात् विगुणः स्वधर्मः श्रेयान् स्वधर्मे निधनं श्रेयः परधर्मः भयावहः। एतस्य तात्पर्यम् परधर्माचरणस्य अपेक्षया स्वधर्माचरणम् उत्तमम्। स्वधर्मे नाशोऽपि श्रेयः परधर्मः तु नाशाय एव। भवान् जानाति वा एतस्य श्लोकस्य प्रथमः पादः श्रेयान् स्वधर्मो विगुणः इति भारतीयथलसेनायाः मद्रास् रेजिमेण्टस्य ध्येयवाक्यम् अपि अस्ति। प्रधानमंत्री नरेंद्र मोदी रायपुरे आरक्षि महानिदेशकानां च षष्ठीतमस्य अखिल भारतीय सम्मेलनस्य अध्यक्षतां कृतवान्। सम्मेलने राष्ट्रीय सुरक्षा प्राथमिकतासु सविस्तृतं विचारविमर्शः जातः। विचारक्रमे तावत् 47-अधिक-2000तमवर्षपर्यन्तम् आरक्षिविभागीयसम्बद्धानां विविधविषयाणां परिष्करणे चर्चा अभवत्। ध्यातव्यमस्ति यत् सम्मेलनस्य विषयः विकसितं भारतं सुरक्षायाः आयामः इति आसीत्। समग्रतः एतस्मिन् सम्मेलने वामपन्थोग्रवादातङ्कवाद निरोधापद प्रबंधन महिला सुरक्षादि विषयेषु प्रमुखेषु भारतस्य सुरक्षा प्रकरणेषु विस्तृत चर्चा जाता। निखिले अपि देशे मतदातृसूचीम् इतोपि सम्पूर्णां विधातुं प्रयासाः सततं जायमानाः सन्ति। राजनीतिकदलानां विचारान् अपि आधृत्य 12 संख्याकेषु राज्यकेन्द्रितशासितप्रदेशेषु SIR इत्येतेन सम्बद्धायाः प्रक्रियायाः कृते एकसप्ताहावधिकसमयसीमा वर्धनं निर्वाचनायोगेन अभ्युपगतमस्ति। तावत् SIR इत्येतेन सम्बद्धायाः प्रक्रियायाः क्रमे अनेकराज्येषु राजनीतिकक्रमः विशेषतः एधमानः अस्ति। एतं विषयमालक्ष्य पश्चिमबङ्गालराज्ये आरोपप्रत्यारोपक्रमः सततं जायमानः अस्ति। सहैव असम गोवादिराज्येषु अपि बहुविधाः सम्बद्धाः विवादपराः विषयाः चर्चाक्रमे प्रामुख्यं भजमानाः सन्ति इति। शीर्षन्यायालये अनेकानि प्रकरणानि वादश्रवणार्थम् अद्य क्रमबद्धानि सन्ति। तावत् दिल्ल्यां राष्ट्रियराजधानीक्षेत्रे च प्रदूषणमालक्ष्य वादश्रवणम् अद्य संकल्पितमस्ति। सहैव वक्फ संशोधनविधौ अथ श्रीकृष्णजन्मभूमिप्रकरणे अपि वादश्रवणम् अद्य एव जायेत। दितवाह इत्याख्यः चक्रवातः अधिकापीडक्रमात् परं सम्प्रति तुलनया अल्पवेगवान् जातः अस्ति। साम्प्रतं चक्रवातस्थितिः तमिलनाडु पुडुचेरी तटक्षेत्रतः दूरे एव प्रोच्यते।
यद्यपि दक्षिणवर्तिराज्येषु अधिकवेगयुतवातेन सह अधिकवृष्टेः क्रमः अनुभूयमानः अस्ति, तथापि राज्यप्रशासनानि तत्र तत्र सञ्चेतनास्तरे सर्वविधसहायतार्थं सन्नद्धानि सन्ति इति विशेषः। भारत दक्षिणाफ्रीका देशयोः मिथः क्रिकेट क्रीडायाः स्पर्धात्रयान्विता एकदिवसीया श्रृङ्खला ह्यः प्रभृति समारब्धा जाता। द्वयोः दलयोः मध्ये ह्यः एतस्याः एकदिवसीयश्रृङ्खलायाः प्रथमा स्पर्धा रांचीनगर्याः झारखण्ड स्टेट क्रिकेट एसोसिएशन इत्याख्ये अन्ताराष्ट्रिये क्रिकेट क्रीडाङ्गणे जाता। तत्र भारतीयदलेन 49,300 धावनाङ्काः समर्जिताः। भारतीयदलाय विराट कोहली इत्यसौ सर्वाधिकान् 35,100 धावनाङ्कान् अर्जितवान्। रोहित शर्मा, दलनायकः KL राहुल इत्यसौ च क्रमशः 57 धावनाङ्कान् 58 धावनाङ्कान् अर्जितवन्तौ। ततः दक्षिणाफ्रीकादलेन विजयाय विनिर्धारितानां 50,300 धावनाङ्कानां प्रत्युत्तरे स्वेषां समेषां 10 स्तोभानां हानिपुरस्सरमपि रोमाञ्चकरीत्या 32,300 धावनाङ्काः समर्जिताः। अतः स्पर्धायाम् एतस्यां 17 धावनाङ्कैः पराजयः प्राप्तः। भारतीयदलस्य विराट कोहली इत्यसौ भद्रतरप्रदर्शनबलात् स्पर्धाक्रीडकः ख्यापितः जातः। अवधातव्यमस्ति यत् एतस्याः एकदिवसीयशृङ्खलायाः स्पर्धायाः पूर्वं भारतदलविरुद्धं स्पर्धा द्वयान्विता निकषशृङ्खला तु दक्षिणाफ्रीकादलेन सम्प्रभुत्वं विजिता आसीत्। तावत् अवधातव्यमस्ति यत् द्वयोः दलयोः मध्ये एकदिवसीयशृङ्खलायाः द्वितीया स्पर्धा रायपुरनगरे परश्वः नाम डिसेम्बर् मासस्य 3 दिनाङ्के क्रीडिष्यते इति। हॉकी क्रीडायाः प्रसिद्धायाः सुल्तान अज़्लान् शाह कप इत्याख्य प्रतियोगितायाः अन्तिमे निर्णायके च संघट्टे ह्यः भारत बेल्जियम देशयोः मध्ये रोमाञ्चकरं प्रदर्शनं क्रीडाप्रेमिभिः साक्षात् कृतम्। मलेशिया देशस्य इपोह नगरे ह्यः भारत बेल्जियम दलयोः मध्ये जाते संघट्टविशेषे बेल्जियम दलेन भारतदलविरुद्धं 0-1 गोलाङ्कं समर्ज्य विजयश्रियः समर्जनं विहितम्। एतेन विजयेन हि बेल्जियम दलेन हॉकी क्रीडायाः प्रसिद्धा सुल्तान अज़्लान् शाह कप इत्याख्या प्रतियोगिता प्रथमवारं विजिता। यद्यपि हॉकी क्रीडायाः प्रसिद्धां सुल्तान अज़्लान् शाह कप इत्याख्य प्रतियोगितां षष्ठवारं जेतुं दत्तमनस्कं भारतीयं दलं बेल्जियम दलं यथाशक्यं पराजितं स्यात् तथा प्रयत्नं विहितवत्। परं बेल्जियम दलस्य श्रेष्ठ प्रदर्शनकारणात् भारतीयदलस्य षष्ठक्रमिकः एतत् प्रतियोगिता जयपरः स्वप्नः न पूर्णः जातः। ध्यातव्यमस्ति यत् भारतेन एतस्याः निर्णायकस्पर्धायाः पूर्वं कैनडा दलं सम्प्रभुत्वं पराजितमासीत्। अथ बेल्जियम दलमपि तावत् न्यूजीलैंड दलं पराजित्य एतस्यां निर्णायकस्पर्धायां भारतदलसम्मुखम् आयतमासीत्। समग्रतः भारतीयदलस्य क्रीडकाः एतस्यां प्रतियोगितायाम् उत्कृष्टं प्रदर्शनं कृतवन्तः। परं निर्णायकस्पर्धायां बेल्जियम दलं भद्रतरं प्रदर्शनं विधाय प्रतियोगिताजयरूपं प्रकृष्टम् उपाधिं विजितवत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।